पञ्चाशत् सर्गः वृक्षबिलप्रवेशः सहताराङ्गदाभ्यां तु सङ्गम्य हनुमान् कपिः विचिनोति स्म विन्ध्यस्य गुहाश्च गहनानि च सिंहशार्दूलजुष्टाश्च शिलाश्च सरितस्तथा विषमेषु नगेन्द्रस्य महाप्रस्रवणेषु च आसेदुस्तस्य शैलस्य कोटिं दक्षिणपश्चिमां तेषां तत्रैव वसतां सकालो व्यत्यवर्तत स हि देशो दुरन्वेषः गुहागः नवान् महान् तत्र वायुसुतः सर्वं विचिनोति स्म पर्वतं परस्परेण रहिता अन्योन्यस्या विदूरतः गजो गवाक्षो गवयः शरभो गन्धमादनः मैन्दश्च द्विविदश्चैव सुषेणो हनुमानपि अङ्गदो युवराजश्च तारश्च वनगोचरः गिरिजालावृतान् देशान् मार्गित्वा दक्षिणां दिशं विचिन्वन्तस्ततस्तत्र ददृशुर्विवृतं बिलम् दुर्गमृक्षबिलं नाम दानवेनाभिरक्षितं क्षुत्पिपासा परीताश्च श्रान्ताश्च सलिलार्थिनः अवकीर्णं लतावृक्षैः ददृशुस्ते महाबिलं ततः क्रौञ्चाश्च हंसाश्च सारसाश्चापि निष्क्रमन् जलार्द्राश्चक्रवाकाश्च रक्ताङ्गा पद्मरेणुभिः ततस्तद्बिलमासाध्य सुगन्धिदुरतिक्रमम् विस्मयव्यग्रमनसः बभूवुर्वानरर्षभाः सञ्जातपरिशङ्खास्ते तद्बिलं प्लवगोत्तमाः अभ्यपद्यन्त संहृष्टाः तेजोवन्तो महाबलाः नानासत्त्वसमाकीर्णं दैत्येन्द्रनिलयोपमम् दुर्दर्शमतिघोरं च दुर्विगाहं च सर्वशः ततः पर्वतकूटाभः हनुमान् पवनात्मजः अब्रवीत् वानरान् सर्वान् कान्तारवनकोविदः गिरिजालावृतान् देशान् मार्गित्वा दक्षिणां दिशं वयं सर्वे परिश्रान्ताः न च पश्याम मैथिलीम् अस्माच्चापि बिलाध्वंसाः क्रौञ्चाश्च सहसारसैः जलार्द्राश्चक्रवाकाश्च निष्पतन्ति स्म सर्वतः नूनं सलिलवानत्र कूपो वा यदि वा ह्रदः तदा चेमे बिलद्वारे स्निग्धास्तिष्ठन्ति पादपाः इत्युक्तास्तद्बिलं सर्वे विविशुस्तिमिरावृतम् अचन्द्रसूर्यं हरयः ददृशूरो महर्षणं निशाम्य तस्मात् सिंहांश्च तांस्तांश्च मृगपक्षिणः प्रविष्टा हरिशार्दूलाः बिलन्तिमिरसंवृतं न तेषां सज्जते चक्षुः न तेजो न पराक्रमः वायोरिव गतिस्तेषां दृष्टिस्तमसि वर्तते ते प्रविष्टास्तु वेगेन तद्बिलं कपिकुञ्जराः प्रकाशमभिरामं च ददृशुर्देशमुत्तमम् ततस्तस्मिन् बिले दुर्गे नानापादपसङ्कुले अन्योन्यं सम्परिष्वज्य जग्मुर्योजनमन्तरम् ते नष्टसंज्ञास्त्रिषिताः सम्भ्रान्ता सलिलार्थिनः परिपेतुर्बिले तस्मिन् कञ्चित्कालमतन्द्रिताः
ते कृशादीनवदनाः परिश्रान्ता प्लवङ्गमाः आलोकं ददृशुर्वीराः निराशा जीविते तदा ततस्तं देशमागम्य सौम्यं वितिमिरं वनं ददृशुः काञ्चनान् वृक्षान् दीप्तवैश्वानरप्रभान् सालां स्थालांश्च पुन्नागान् ककुभान् मञ्जुलान् धवान् चम्पकान्नागवृक्षांश्च कर्णिकारांश्च पुष्पितान् स्तबकैः काञ्चनैश्चित्रैः रक्तैः किसलयैस्तथा आपीडैश्च लताभिश्च हेमाभरणभूषितान् तरुणादित्यसङ्काशान् वैदूर्यमयवेदिकान् विभ्राजमानान् वपुषा पादपांश्च हिरण्मयान् नीलवैदूर्यवर्णाश्च पद्मिनीपतगावृताः महद्भिः काञ्चनैः पद्मैः पृता बालार्कसन्निभैः जातरूपमयैर्मत्स्यैः महद्भिश्च स कच्छपैः नळिनीस्तत्र ददृशुः प्रसन्नसलिलावृताः काञ्चनानि विमानानि राजतानि तथैव च तपनीयगवाक्षाणि मुक्ताजालावृतानि च हैमराजतभौमानि वैदूर्यमणिमन्ति च ददृशुस्तत्र हरयः गृहमुख्यानि सर्वशः पुष्पितान् फलिनो वृक्षान् प्रवालमणिसन्निभान् काञ्चनभ्रमरांश्चैव मधूनि च समन्ततः मणिकाञ्चनचित्राणि शयनान्यासनानि च महार्हाणि च यानानि ददृशुस्ते समन्ततः हैमराजतकांस्यानां भाजनानां च सञ्चयान् अगरूणां च दिव्यानां चन्दनानां च सञ्चयान् शुचीन्यभ्यवहार्याणि मूलानि च फलानि च महार्हाणि च पानानि मधूनि रसवन्ति च दिव्यानामम्बराणां च महार्हाणां च सञ्चयान् कम्बलानां च चित्राणाम् अजिनानां च सञ्चयान् तत्र तत्र च विन्यस्तान् दीप्तान् वैश्वानरप्रभान् ददृशुर्वानराशुभ्रान् जातरूपस्य सञ्चयान् तत्र तत्र विचिन्वन्तः बिले तस्मिन् महाबलाः ददृशुर्वानराशूराः स्त्रियं काञ्चिददूरतः तां दृष्ट्वा वृषसन्त्रस्ताः चीरकृष्णाजिनाम्बरां तापसीं नियताहारां ज्वलन्तीमिव तेजसा विस्मिता हरयस्तत्र व्यवातिष्ठन्त सर्वशः पप्रच्छ हनुमांस्तत्र कासित्वं कस्य वाबिलं ततो हनुमान् गिरिसन्निकाशः कृताञ्जलिस्तामभिवाद्य वृद्धां पप्रच्छ का त्वं भवनं बिलं च रत्नानि हेमानि वदस्व कस्य इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे ऋक्षबिलप्रवेशो नाम पञ्चाशत् सर्गः।